कृष्ण अथाष्टादशोऽध्यायः मोक्षसंन्यासयोग गीतेचे निष्कर्ष अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशि निषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षण दोषवदित्येके कर्म प्राहुर्मनीषिण यज्ञदानतपःकर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपःकर्म त्याज्यं कार्यमेव तत् यज्ञो दानतपश्चैव पावनानि मनीषिणम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासो कर्मणो नोपपद्यते मोहात् तस्य परित्यागो तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशो भयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्टा कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्नसंशयः न हि देहभृता शक्य त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति त्यागिनं प्रेत्य न तु सन्न्यासिनः क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक्विदं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीर वाङ्मनोभिर्यत् कर्म प्रारभते नरं नयं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैव सति कर्तारम् आत्मानं केवलं तयः पश्यत् कृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सैमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधः कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रह दानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथा पश्रेण्यतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विदान् विद्धि सर्वस्य भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदे कस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितं रागद्वेषतकृतम् अफलप्रेप्सुनः कर्म यत्तत् सात्विकमुच्यते
साहंकारेण पापुनः क्रियते बहुलायासं तद्राजसमुदारितम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नाहं वादी धृतित्साहसमन्वित सिद्ध सिद्धो निर्विकारः कर्ता सात्विक उच्यते